ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ दशमोऽध्यायः। श्री भगवानुवाच गुरुर्देवो महाभागो शृण्वे परमं वचा यत्तेऽहं प्रीयमाणाय वक्ष्यामि तथा मया न मे विदुषुर्गुणा प्रभवन् न महर्षयः अमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिच्च वेत्ति लोकं महेश्वरम् असम्मूढसमर्थेषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयाच भवमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव प्रतर्पिता महर्षयः सप्तपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमः प्रजा एतां विभूतियोगेन च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वः प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विता मच्चित्तमगतप्राणान् बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजता प्रीतिपूर्वकं यथापि बुद्धियोगिन्तं येन मामुपयन्ति ते तेषामेवानुकम्पात् अहं मज्ञानजं तमः नाशयामात्मभावस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परं भवनं पुरुषं शाश्वतं दिव्यम् आदिदेवमजं दिवम् आहुस्तामर्षयः सर्वे देवर्षि नारदस्तथा असितो देवलयग्रासः स्वयञ्चैव ब्रवर्षिणे सर्वमेतमृगं मन्ये ब्रह्मायदसि केशव न हि ते भगवन् व्यक्ति विदुर्देवान् दानवः स्वयमेवात्मनात्मानं वित्तत्तं पुरुषोत्तमं भूतभावनभूतेषु देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्यात्मविभूतया याभिर्विभूतिभिर्लोका इमां तं व्याप्य तिष्ठसि कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया विस्तारेणात्मना योगो विभुङ्क्ते च जनार्दन भूय कथय तृप्तिर्हि शृणोतो नास्ति मे मृतं श्रीभगवानुवाच अन्तते गतयिष्यामि दिव्यात्मविभूतया प्राधान्यत्र कुरु प्रेष्ठ नास्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूतशयस्थिता अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णु ज्योतिषारविरंशना मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि विरतेशक्षरक्षसः वसूनां भावकश्चास्मि मेरुशिखरिणामहं पुरोदशां च मुख्यं विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरा महर्षीणां मृगर्ः गिरामस्येकयक्षः यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालया अश्वत्थसर्ववृक्षाणां देवर्षीणां च नारदा गन्धर्वाणां चित्ररसः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि मां ततोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनुनामस्मि कामधो
प्रजनश्चास्मि कन्दर्पस् सर्पानामस्मि वासुकी अनन्तचास्मि नागानां वरुणो यादसामहं पितॄणामर्मया चास्मि यमसंयामतामहं प्रह्लादचास्मि दैत्यानां कालकलयतामहं मृगूणां च मृगन्धेन वैनते यक्षपक्षिणां पवनं पवतामस्मि रामशस्त्रभृतामहं जसानां मकरश्चास्मि मुद्रसामस्मि जानन् सर्गाणामतिरन्तच्च मध्यं चैरवनमर्जुन अध्यात्मविद्याविद्यानां वादप्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वसामस्यकस्य च अहमेवाक्षरं कालो दाताः विश्वतोमुखं मृत्युः सर्वहरच्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्यच नारीणां स्मृतिर्मेधा धृतिक्षमा बृहत्सां तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षाणां ऋतूनां कुसुमाकरः दूते चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यास कवीनामुशना कविः गणवदमयतामस्मि नीतिरस्मि चिकीर्षतां मौने चैवास्मि गिर्याणां ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्सा मया भूते चराचरं नान्तोऽस्मि मम दिव्यानां विभूतीनां परन्तप एष तुते शतप्रोक्तो विभूते विस्तरो मया यद्यत् विभूतिमत्सत्त्वं श्रीमद्दुर्जितमेव वा तत्तदेवावगच्छतं मम तेजोससम्भवम् अथवा बहुनैतेन किं तवार्जुन विष्टभ्यामिमं कृष्णम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे योगो नाम दशमोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः रक्षन्दा